श्री दुर्गाय नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ॐ परतं चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्नेयस्तत्त्वं ऋग्वेदः स्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेशो चाप परिधानचूलं भुसुण्डिं शिरः शङ्खं सन्ददतिं करे स्त्रीनयनां शर्वाङ्गोसावृतां नीलासं दुते मास्यपाददशकां सेवे महाकालिकां यामस्तोतस्वपिते हरो कमलजो हनतुं मधुं केटवम्। ॐ नमः चण्डिकाय। ॐ ऐं मार्कण्डे वाच सावरणिः सूर्यतन्यो यो मनुः कथयतेष्टमः निशामयो तदुत्पत्तिं विस्तराद वदतो मम महामायानुभावेन यथा मन्वन्त्रादिपः स बभूव महाभागः सावर्णे स्तनयो रवे स्वारो चीसे अन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरतो नाम राजा भूतसमस्ते क्षितिमण्डले तस्य पालयतः सम्यक् पुत्राणि वोरसान् बभूवुः शत्रवो भुवः कोलाविदवंशिनस्तदा तस्य तेरभवद योधमति प्रबलदण्डिनः न्यूनेरपि स तेरयोद्धे कोलाविद्वंशे विरजितः ततः स पुरमायातो निजदेशाधिपो अभवत् आकान्तः स महाभागः ते तदा परबल्लारिभिः अमात्यैर् बलिभिर्दुष्टैर् दुर्बलस्य दुरात्मभिः कोसो बलं चापहृतं तत्रापि शौपुरे ततः ततो मृग्यावयाजेन ऋतस्वामयः स भूपतिः एकाकी हैमारुह्य जगाम गहनं वनं स तत्राश्रममद्राचिदः द्विज्वर यस्य मेधसः प्रशान्त स्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थो कञ्चित् सकालं च मुनिना तेन सत्कृतः ईतस्य चेतस्य च विचिरङ्ग स तस्मिन् मुनिवराश्रमे सोऽचिन्त्य तदा तत्र ममत्वाकृष्ट
चिरचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पौरमहीतस मदवृत्तेः तेरसदवृत्तिर्धर्मतः पालयते न वा न जाने सप्रधानो मे सुरहस्ति सदा मदः मम वैरिवशं यातः तान् भोगान् उपलभस्यते ये ममानुगता नित्यं प्रसादधनभोजने अनुवृत्तिं ध्रुवं ते अद्य कुर्वन्त्यन्य महीवृताम् असम्यग्वय यशीलेस्ते कुर्वदे सततं वयं सञ्चितः सोऽवति दुःखेन क्षयं कोशो गमिष्यति एतच्च चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विद्याकस्मात्त्वं दुर्मना इव लज्यसे इत्याकर्ण्य वचस् तस्य गोपतेः प्रणयोदितं प्रत्यावाच स तं वैश्यः प्राश्रयावन्तो नृपं वैश्यवाच समार्दीनां वैश्यो अहमुत्पन्नो धनिनां कुले पुत्रदारेर्निरस्तस्य च धनलोभाद् साधुभिः विहीनश्च धनेर्दारेः पुत्रेरादाय मे धनं वनं वयागतो दुःखी निरस्तस्य चार्तबन्धुभिः सोऽहं नावेदिं पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां चकाराणां चात्र संस्थितः किं नो तेषां गृहे क्षेमं किं नो साम्प्रतं कथं ते किं नो सद्वृता दोवृता किं नो मे सुताः राजोवाच ये निरस्तो भवान् लुब्धे पुत्रदारादेवीर्धनेः तेषो किं भवत अस्नेहं नो बदनाति मानसम् एवम् एतद्धाता प्राभवानस्मजगतं वचः किं करोमि न बदनाति मम निष्ठुरतां मनः ये सन्त्याज्य पितृस्नेहं धनलोभेर्निराकृतः पतिस्वजन् हाद्रं जोहारदे ते स्वेव मे मनः किमेतेन नाभिजानामि जागननपि महामते यत् प्रेम प्रवरं चित्तं विगुणेष्वपि बन्धुषो तेषां कृते मे निःश्वासो दोरमनस्यं च जायते करोमि किं यन्मनसते स्वप्रीतिसो निष्ठुरं मार्कण्डेयवाच ततस्तो सहितो विव्रतं मुनिं समुपस्थितो स
समार्दीनाम वैश्योऽसो स च पार्थिव सतमः कृत्वा तो यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथासजिच्च चक्रतुर्वैश्य पार्थिवो राजोवाच भगवन् अस्त्वामहं प्रष्टुम् इच्छाम्येकं वदश्व तत् दुःखाय जनमे मनसः स्वचिताय ततां विना मम त्वं गतराजस्य राज्यमे स्वखिलेष्वपि जानातो अपि यथागस्य किमेतेन मुनिसतमा अयं च निकृतः पुत्रे दारे विभृत्ये तथोजजितः स्वजनेन च संयज्ञस्तेषु आद्री तथा पयति एवेश तथा च द्वाभ्यतयान्तदुःखितो दृष्टदोषे अपि विषये मम त्वा कृष्टमानसो तत् किमेतेन महाभाग यनमोहो ज्ञानिनो रवे ममायस्य च भवत्येषा विवेकानन्दस्य मूढता ऋषिर्वाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चेवं पृथक् पृथक् दिवान्धा प्राणिनः केचिद्रागावन्धास्तथा परे केचिदिवा तथा रात्रो प्राणिन अस्तुल्यदृष्टय ज्ञानिनो मनुजाः सत्यं किमतो तेनायि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यदेषां मृगपक्षिणां मनुष्याणां च यदेषां तुल्यमन्न तथोभयो ज्ञाने अपि सति पश्येतान् पतङ्गान् छावचन्दुषो कनमोछा धृतान् मोहात् क्रियमाणानपि क्षुधा मानुषा मनोजव्याघ्र सभिलाषा सुतान् व्रते लोभात् प्रतया उपकाराय ननवेतान् किं न पश्यसि तथापि ममता वर्ते मोघरते निपातिताः महामाया प्रभावेन संसारे स्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगदपते महामाया अरिष्टेषा दया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा व्लादा कृष्यमोहाय महामाया प्रयच्यते तया विसृज्यते विश्वं जगदेत च चराचरं शेषा प्रसन्ना वरदा नृणां भवते मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातने संसारबन्ध हेतुश्च सेव सर्वेश्वरेश्वरे राजोवाच
भगवन् कायी सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सकर्मास्यायश्च किं द्विज यत् प्रभावा च सा देवी यस्वरूपा यदोद्भवा तत्सर्वं श्रोतुमिच्छामि तवतो ब्रह्मविद्यामवर ऋषिर्वाच नितये सा जगन्मूर्तिः तया सर्वमिदं ततमा तथापि तत्समुत्पत्तिर्बहुधा सूर्यता मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापयाभिधीयते योगनिद्रां यदा विष्णुर्जगत् ये कारणविकृते आस्तीर्य शेषं भजत कल्पान्ते भगवान् प्रभो तदा द्वासुरो घोरो विख्यातो मधुकेटवो विष्णु कर्णमलोदूतो हन्तुं ब्रह्माणमुदतो स नाभिकमले विष्णो स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं तोष्टा योगनिद्रां कामेकाग्रहृदयाय स्थितः विबोधनार्थाय हरे नेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर्तुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वैश्यकारः स्वरात्मिका सुधा त्वमाचरे नित्ये हृदमात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचचार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेत ददायते विश्वं त्वयेतदाश्रित्यते जगत् त्वयेत पाल्यते देवी त्वमतस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृति रूपान्ते जगतो अस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृति अस्त्वं च सर्वस्य पुत्र्यविभाविनी कालरात्रिर्महारात्रिर्महोरात्रिश्च दारुणा त्वं श्रीस्त्वं ईश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिः तथा तुष्टिस्त्वं शान्तिः शान्तिरुच खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा संघिनी चापिनी बाणभूसुण्डी परिगायुधा सौम्या सौम्यतरा शेष सौम्ये व्यास्वती सुन्दरी परापराणां परमात्मेव परमेश्वरी यच किञ्चित्वा कवचिद्वस्तु सदस्वत्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किमस्तु यसे तदा यया त्वया जगतस्त्रष्टा जगत्पालयति
त्वदीयो जगत् सोऽपि निद्रावसन्नीतः कस्त्वाम् स्तोतुमीश्वरः विष्णो शरीरजनमहमिषाणेव च कारिता ते यतो वदस्त्वां कः स्तोतुं शक्तिमान् भवेत् सात्वम् इति तं प्रभावे श्वेरो दारिर्देवी संस्तुता मोयेतो दुराधरसा वसोरो मधुकेटभो प्रबोधं च जगत्स्वामी नियतां च युतो लघो बोधश्च क्रियतामस्य हन्तुमेतो महासुरो ऋषिर्वाच एवम् अस्तुदा तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकेटभो नेत्रास्य नासिका बाहो हृदेभ्यः तथोरसः निर्गम्य दर्शने ततस्तो ब्रह्मणो अव्यक्तजन्मनः उतस्थो च जगन्नाथः तया मुक्तो जनार्दनः एकार्ण व्ययीस्यनाथतः सदृशे च तो मधुकेटभो दुरागमाना वदे वीर्यपराक्रमो क्रोधरक्ते क्षणावतुं ब्रह्माणं जनितोदमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरेः पञ्चवर्षसहस्राणि बाहो प्रहरणो विभो तावप्यतिबलोन्मतो महामाया विमोहितो उक्तवन्तो वरोऽस्मतो प्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टो मम वद्यावुभाववे किमन्ये वरेणात्र एतावदति वृतं मम ऋषिर्वाच वञ्चिता भयामीति तदा सर्वमापोमयं जगत् विलोक्य ताभ्यां गदितो भगवान् कमलेशनः आवां जयेनाय द्रोवे सलीलेन परिबलोता ऋषिर्वाच तदेतयुक्त्वा भगवता सञ्चक्रगदावृता कृत्वा चक्रे च चन्द्रे जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तो भूयः श्रेणो वदामि ते ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकेटभवधो नाम प्रथमोऽध्यायः द्वितीयोऽध्याय विनियोगः ॐ मध्यं चरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णीकछन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायोस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीर्प्रीत्यर्थं मध्यं चरित्रजपे विनियोगः ध्यानम् ओमच्छस्त्रकपरसं गदेशो पुलिसं पद्मं धनुष्कुण्टिकां दण्डं सटिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसूदर्शने च ददतिं हस्ते प्रशनानना सेवे सेरिवमर्दिनी
महालक्ष्मीं सरोजे स्थितां ॐ ह्रीं ह्रीसीर्वाच देवासुरं वो दुग्धदं पूर्णं वद सतं पुरा महिषे असुराणां दिवे देवानां च पुरन्दरे तत्र सुरेर्महावीर देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो महिषासुरः ततः पराजिता देवापदं योनिं प्रजापतिं पुरस्कृत्य गतः तत्र यद्रेष गरुडध्वजो यथा वीतं तयोः तद्वन् महिषासुरचेष्टितं त्रिदशः कथयामासुरदेवाविभवो विस्तरं सूर्येण दाग्रण्य निनेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् सस्वयमेवाधितिष्ठति स्वर्गान् निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मत्रया महिषेण दुरात्मना एतद्वा कथितं शर्वं मरारिविचेष्टितं शरणं वः प्रपन्नाः अश्मो वदस्तस्य विचिन्त्यताम् इति तं निस्मयदेवानां वचांसि मधुसूदनः चकार कोपं समुष्य भ्रुकुटिकुटिलाननो ततो अति कोपपूर्णस्य चक्रेणो वदनाततः निश्चक्रां मतेजो ब्रह्मणः सङ्ग्रस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं शमो तेजस स च चैक्यं समगच्छत् अतीव तेजसकूटं ज्वलनकमिव पर्वतं दाद्रीसुस्ते सुरास्तत्र ज्वाला वयातगिदिकन्तरम् अतोलं तत्र तेजः सर्वदेव शरीरजम् एकस्थं तदवन्नारे व्याप्त लोकत्रयं द्विषा यदभुजशाम्भवं तेजस तेनाजायत तन्मुखं याम्येन चावान् केशा भावो विष्णु तेजसा सोम्येन हस्तन्योर्युग्मं मध्यं चेन्द्रेण चाभवद वारुणेन च जम्भोरो नीतं वसतेजसा भुवः ब्रह्मणः तेजसा पादोत्तदङ्गुल्यो अर्कतेजसा वशूनां च काराङ्गुलया भुवेन च नासिका तस्यास्तु दन्ताः सम्भूता प्रजापतेन तेजसा नयन्त्रितयं जगे तथा पावक तेजसा भ्रुवो च सन्ध्य यो तेज शर्वणामनिलस्य च अन्येषां चैव देवानां सम्भवः तेजसां शिवा ततः समस्तदेवानां तेजोराशि समुद्रवां तां विलोक्य मोदं प्रापुरमरा महिषारदितः शूलं शूलाग्निनिष्क्रिष्य ददो तस्य पिनाकदृगः चक्रं च दत्त्वा कृष्ण समुत्पाद्य स्वचक्रतः शङ्खं
च वरुणः शक्तिं ददो तस्य हुतासनः मारुतो दत्तवाङ्गस्य चापं बाणपूर्णे तथे सुदे वज्रमिन्द्रः समुत्पाद्य कुलिसादमरादिपः ददो तस्ये सहस्राचो घण्टामेरावतादगजात् कालदण्डादमोदण्डं पासं चाम्बोपतिर्ददो प्रजापतिश्च चाचमालां ददो ब्रह्माकमण्डलं समससरो धूपेषु निजरसमिन् दिवाकरः कालस्य दत्तवान् खड्गं तस्याशर्म च निर्मलं क्षीरोदश्च चामलं हारमज्रे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरां शर्वबाहुसो नुपुरो विमलो तद्वद ग्रीवेकं नुतमम् अङ्गुल्या करतनानि समसतास्वङ्ग गोलिषु च विश्वकर्मा ददो तस्ये परसं जाति निर्मलम् अस्त्राण्यनेक रूपाणि तथा वेदं च दंसनम् अम्लां पङ्कजां मालां शिरस्य उरसि चापराम् अददच्चल देशतस्ये पङ्कजं चाति शोभनं हिमवान् वाहनं सिंहं रदनानि विवेदानि च ददाव शून्यं शूरयापानपात्रं धनाधिपः शेषश्च शर्वनागेशो महामणि बुभेषितं नागहारं ददो तस्ये दतेयः पृथ्वीरिमा अन्यैरपि सुरैर्देवी उष्णीरायोदे तथा सम्मानिता ननादोचते शाखासां मुहुर्मुहुः तस्या नादेन घोरेण धृतसन् मा पूरितं नभ अमायताते महता प्रदेशब्दो महान् भूत चचोभिः शकलाः लोका समुद्राश्च चकम्बिरे चचालवसोदा चेलो शकलाश्च महीधराः जयति देवाश्च मोदा तामुचो सिंहवाहिनी तोष्टो घोरमुन्नय सचेनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यं मरारयः शन्नद दाखिलसिन्यास्ते समूर्तस्य सुहृदायुधा आह किमेतदिति क्रोधादाभास्य महिषासुरः अभयधावत् तं शब्दमशेषेण सुरेर्वृतः स ददर्श ततो देवीं व्याप्तलोत्र्यां द्विषा पादाक्रान्तया नदभुवं किरीटोललिखिताम्बरां क्षोभिता शेषपातालं धनुर्जयानि शौनेन तां दिशो भुजसहस्रेण संताद व्याप्य संस्थितां ततः प्रवृते योद्यं तया देव्यासुरद्विषाम् शास्त्रातेर्बहुधा मुक्तेरादिविद्दिगन्तरं महिषासुरसेनानीश्च चिचोराज्ञो महासुरः युयुधे चाम्रश्च चानीश्च चतुरङ्गबलान्वितो रथानां यो
ययुते षड्वीरोदग्राह्यो महासुरः अयोध्यायुधानां च सहस्रेण महामनोः पञ्चाशद्विश्च नियोतेरशिलो महासुरः अयोतानां सतेः षड्वीरवासकलो युयुधे गणे गजवाजी सहस्रो गिरणेके परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् न युद्धयत् विरालाख्यो अयुतानां च पञ्चाशद्विरधायुधे युयुधे संयोगे तत्र रथानां परिवारितः अन्ये च तत्रायुधसो रथनागायैर्वृता युयुध संयोगे देव्या स तत्र महासुरा कोटि सहस्रत्रेतो रथानां दन्तीनां तथा अयानां च वृतो युद्धे तत्रापुन्नमहिषासुरः तोम्रेरविन्दिपालेश्च शक्तिवीरमुसले तथा युयुध संयोगे देव्या खड्गे परशुपट्टिसे केचित् चिचुपो शक्ति केचित् पासाङ्ग तथा परे देवीं खड्गप्रारेतो ते तां हन्तुं प्रचक्रमो सापि देवी ततः तानि शस्त्राण्यस्त्राणि चण्डिका निलयेयो प्रचीचेद निजशस्त्र अस्त्रवर्षिणी अनाय असानना देवे अस्त्रमाना सुरऋषिभिः मोचा सुरदेशो शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रोधो दुःसटो देव्या वाहनकेसरी चचारा सुरेसेनेषु वनेष्विव हुतासनः निः श्वासान् मुमुचेयायश्च युध्यमाना रणीयम्बिका त एव सद्य सम्बुधा गणा शतसहस्रशो युयुधोस्ते परशो वीरविन्धिपाला शिवतटिशिले नाशयन्तो असुरगणान् देवीश्च कत्यायुप अम्बृता अवाद्यन्तपटहान् गणान् शङ्खास्तथा परे वृताङ्गश्च ते देवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान् महासुरान् पात्यामास देवानयान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्धवा जान्यान् कस्यत केचित् द्विधा कृतातिजने खड्गपाते तथा परे विबोधिता निपातेन गदया भुवि स्थिरते वेमुष्य केचिरदोदिरं मुसलेन वृषं हता केचिन्ने पतिता भौमो भिन्नः शूलेन वचसे निरन्तरा सरोगेन कृता केचिद्रनाजिरे सेनानुकारिणः प्राणान् मुमोचो श्रीदशासना केषाञ्चिद् भावश्च छिन्न नाशचिन्नग्रीवाः तथा परे शिरांसिं पेतुरन्ये सामन्ये मध्ये विदारिता विच्छिन्नजङ्घा
जङ्घास्त्वपरे पेतुर्वर्यां महासुरा एकबाहवो छेचदना केचिदिव्या विदाकृताः छिन्ने अपि चानि शिरसि पतिता पुनरुत्थिता कबन्धायो गुरुदेव्या गृहीत परमायुधा नानृतोष चापरे तत्र योते दुर्यलया श्रिताः कबन्दास छिन्न शिरस खड्ग सत्यरिष्टे पाणियः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुराः आतीते रत्नागास वे सुरेश वसुन्धरा अगम्या सा भवतत्र यद्रा भूतस्य महारणः सोमनीतोऽज्ञा महानदः सदस्य तत्र प्रसोस ध्रुवो मध्ये चासुर सैन्यस्य वारणासुरवादिनां जनेन तन् महासैन्यं सुराणां तथाम्बिका निन्नेच्छयं यथा वैनस्य त्रिणदारो महाचयं स च सिंहो महानादमुत सृजन्धुतकेस्रः शरीरेभ्यो अमरारिणां शुनिव विचिन्नवते दिव्याग्नेश्च देहे तत्र प्रीतं योद्धं महासुरे यजैसां तुतो सौरदेवा पुष्पवृष्टिमुचो दिवि इति श्रीमार्कण्डेय पुराणे श्रावणिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। तृतीयोऽध्यायः ध्यानम्। ॐ उद्दधानो सहस्रकान्तिं रुञ्चोमां क्षीरोमालिकां रक्तालिप्तपयोदरां जपवटीं वेद्यां विधिम्बरं हस्ता वज्रदधतिं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवीं बदैमांसो रत्नमुकुटां वन्दे अरविन्दे स्थिताम्। ॐ ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्च चिचुरः कोपागयो योद्धुं ताम्बिकां स देवीं सरवरसेन ववर्ष समरे असुरः यथा मेरो गिरे शृङ्गं तोयवर्षेण तोयगः तयस्य च चित्वा ततो देवी लील्ये सरोत्तरान् जघान तुरगान बाणेरयन्तारं चेववाजिनां चिचेद च धनोः शब्द्यो दवजं चाति समुच्छ्रितं विवाद्य चेव गात्रेषु छिन्नधन्वान् मासुरे स च छिन्नधन्वा विरतो हताशवो हृत्सारथि अभयदावत् तां देवीं खड्गचर्मधरो असुरः सिंहमाद्य खड्गेन तीक्ष्णधारेण मूर्धनि आजज्ञान् भोजे स वै देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पपालनृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिचेप च ततस्ततो भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमेवाम्बरात् दृष्ट्वा तदा पत च
शूलं देवी सुलं मुञ्चत तच चूलं सतता तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमुपतो आजगाम गजारूढस्य चामरस्थितसाधनः सोऽपि शक्तिमुमोचाथ देव्यास्तामम्बिका द्रुतं ओङ्कारा विहतां भुवो पाद्यामास निष्प्रभां भग्ना शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिचेप चामरः शूलं बाणेन तदपि सा च छिन्नत ततः सिंहं समुत्पत्य गजकुमान्तरे स्थितः बाहुयोधेन युयोधे तेनोज चेस्त्रिदसारिणा युधयमानो ततस्ततो तूतसमाननागामहिं गतो युयुधाते अतिसंरब्धवो दारुणे ततो वेगात् खमुदपत्य निपत्य च मृगारिणा करग्रहारेण शिरस्य चाम्रस्य पृथक् कृतम् उत्प्रग्रस्य च रणे देव्या शीलावृथादिभिरहतः दन्तमुष्टित लेश्यवकरालस्य निपातितः देवी क्रुधा गदापातिश्च चूर्ण्यामास चोदतं वास्कालं बिन्दिपालेन बाणेशताम्रं तथान्दकम् औग्रास्यम् औग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी विडालास्यासिना कायात् पाद्यामास वेशिरः दुर्धरं दुर्मुखं चोपसरेरनिन्येयं जयम् एवं सञ्च्यमाने तु सवसेने महिषासुरः माहिषेण स्वरूपे त्रास्यामास तान् गणान् कांसचितुण्ड प्रहारेण पुरजीर्वेः तथा परान् लान् गोलताडिताङ्गस्य चान्याङ्गशृङ्गाभयां च विदारितान् वेगेन कांसचिद्प्राणनादेन ब्रह्मेण च निःश्वास पवनेनानियान् पाद्यामास भूतले निपात्य प्रमथानेकं वयधावत् सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततो अम्बिका सोऽपि कोपान् महावीर्यः पुरचुन्न महितलः शृङ्गाभ्यां पर्वतानो चचां सचिचेप च ननाद च वेगभ्रमन् विचुन्ना महितस्य वयसिर्यत लाङ्गगोलेन हतस्य चाब्धिः प्लावयामास सर्वतः दूतशृङ्ग विभिन्नायुश्च खण्डं खण्डं ययोर्घ्नः श्वासा नीलास्ताः सतसो निवेदोर्नवसो अचला इति क्रोधसमाधमात्र मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदा करोत् सा क्षिपत्वा तस्य वेपासं तं बबन्ध महासुरं तत्याज मायिसं रूपं सोऽपि बद्धो मामृदे तथा सिंहो अभवत् सद्यो यावत् स्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपा निरदृश्यत तत एवासो पुरुषं देवी चिचेद सायके तङ्गखड्ग चर्मणा साद्रं ततः सोऽगुण महागजः
करेण च महासिंहं तं चकर्ष जगरज च करस्तस्थो करं देवी खड्गेन निरकृन्तत ततो महासूरो भूयो मायिसं बपुरायितितः तथैव चोप्यामास त्रैलोक्यं सचराचरं तथा क्रोधा जगन्माता चण्डिका पानमुत्तमं पपपूर्णा पूर्णस्य चैव जहासारुणलोचना अनर्ध चासुरः सोऽपि बलवीर्यं दोदधत विष्णाभ्यां च जिजेव चण्डिकां प्रतिबोधरान् सा च तान् गहिताङ्गस्तेन गृह्णयन्ति सर्वत्करे वाच तं मदोदधुत मुखरागा कुलाचरं देव्योवाच गर्जनं मूढमधो यावदपि मामयं मया त्वयि हतेऽग्रेव गर्जन्स्यन्त्यासो देवताः ऋषिर्वाच एवम् उक्त्वा समुत्पत्य सारूढा तमासुरं पादेनाक्रम्य कण्ठे च शूलेन मदायत ततः सोऽपि पदाक्रान्तस्य तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्या वीरेण संवृतः अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासेना देव्या शिरस्य चित्वा निपातितः ततो हाहाकृतं शर्वं दैत्यसैन्यं ननासतत प्रहर्षं च परमं जगमो सकला देवतागणः तौष्टवस्तां सुरा देवीं स दिव्येन महर्षिभिः जगोरगन्धर्वपतयो नानिऋतुश्चाप्सरोघ्नः इति श्रीमार्कण्डेय पुराणे शावणिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। चतुर्थोऽध्यायः ध्यानम्। ॐ कालाग्रावां कटाचेररिकुलभयदां मौलिवदतेन दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करेरोद्वहन्तीं त्रिनेत्रां सिंहस्य कन्दादिरूढां त्रिभुवनं खीलं तेजसा पूरयन्तीं जयाये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामेः। ॐ ऋषिर्वाच सत्रादयः सुरगणा निहत्ते अतिवी तस्मिन् दुरागमने सुरारिबले च देव्या तां तुष्टो प्रणति नम्र शिरोधरासां वागभिः प्रहर्षपुल्लकोदगं चारो देहा देव्या यया तदनीदं जगदात्मा सत्तया निःशेष देवगणशक्ते समोह मूर्तया तामम्बिकां खिलदेवमहर्षि पूजयां भक्त्या नतासं विद्यातो शुभानि शानः यशस्याः प्रभावमतोलं भगवानन्तो ब्रह्मा हरश्च नाहि वक्तोमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नासाय
चासोभयस्य मतिं करोतु या श्रीस्वयं सुकृतिना भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदये स्वबुद्धि सतां कुलजनप्रभवस्य लज्जा तां त्वां नतः सम्परिपाल्य देवि विश्वं किं वर्ण्याम तव रूपं चिन्त्यामेतत् किं चाति वीर्यं सुरचकारी पुरी किं चावेशो चरितानि तवादूतानि सर्वेषु दिव्यसुरदेवगणादिकेशो हेतोः समस्तजगतां त्रिगुणाभिदोषे नरगायसे हरिहरादिभिर्व्यापारा सर्वा श्रेयाखिलमिदं जगदंसभूतमवैया कृता हि परमा प्रकृतिस्त्वमाद्या यशस्याः समस्तसुरता समुत्तीर्णेन त्रेतिं प्रयाति शकलेषु मखेषु देवी स्वाहासि वे पितृगणस्य च त्रेतिहेतो रोजचार्यसे तोमत एव जनेष्वदा च या मुक्ति हेतोर्विचिन्त्य महाव्रता तव मभ्यास्यासे सुनीयते इन्द्रयत तव सारिः मोक्षार्थे वीरमुनि वीरसतमसतदोषे विद्यासे सा भगवती परमा हि देवी शब्दात्मिका स्वीमलगरेयजुषां निधान मुदगितरम्य पदपाठवतां च सामना देवी त्रये भगवते भवभावनाय वाता च सर्वजगतां परमात्रे हन्त्रे मेधासे देवी विदिता किल शास्त्रसारा दुर्गासे दुर्ग भवसागरनोरशङ्गा श्रीकेटभारे हृदयेक प्रीतादिवास गौरी तौमे शशिमौली कृतप्रतिष्ठा ईषत् साहसं मलं परे पूर्णचन्द्र बिम्बा नौकारे कनकोतं कान्तिकान्तम् अत्यदतोतं प्राहृत मातृसा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तो देवी कुपितं भ्रुकुटीग्राल मुद चषसाङ्क सादृश चवे यन्न सद्यः प्राणान् मोच महिष हस्तगतिव चित्रं केरजीवयते हि कुपितान्तक दर्शनेन देवी परसिद्ध परमा भवति भवाय सद्यो विनाशयसि कोपवते कुलानि विज्ञात मेतदधुनेव यदस्यत मेत न नित्यं बलं शोविपुलं महिषासुरस्य ते सम्मता जनपदे
शोधनानि तेषां यशांसि न च सिद्धते धर्मवर्गः धन्यास्तायेव वृथात्मजा वृत्यधारा येषां सदा व्याहोदयदा भवते प्रसन्ना धर्म्यानि देवी शकलानि शदेव कर्मा नित्याद्रितः प्रतिदिनं स्वकृते करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लल्लोकत्रये अपि फलदा ननो देवी ते दुर्गे स्मृता हरसि भीतिं शेषजन्तोः स्वस्ते अस्मृता मतिं शोभां ददासि दारिद्र्य दुःखभयहारिणि का तव धन्या सर्वोपकारकरणाय सदा रचिता जगदोपेति सुखं तथेते कुर्वन्तो नाम नरकाय चिराय पापं संग्राममृत्युं दिगम्य दीपं प्रयान्तो मतवेदि नोऽहं एतान् विनिहंसि देवी दृष्टवेव किं न भवति प्राकरोति भस्म सर्वा सुरा नरेषु यत् प्रयेणोऽसि सद्रं लोकान् प्रयान्तो रिपुवोऽपि सहस्रपोता इति तं मतिर्भवति ते स्वभीतेऽति साध्वी खड्गप्रभानि विषपूरणे तथोग्रे शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलय वंशो मदिनदुःखण्डद योग्याननं तव विलोक्यतां तदेतत् दोरवृतसमनं तव देवी शीलं रूपं तथेतद् विचिन्त्यमतुल्यमन्ये वीर्यं चान्द्रे एतदेव प्राक्रमाणा वैरीष्वपि प्रकटीते उदया त्वव एततं केनोपमा भवतो ते अस्य पराक्रमस्य रूपं च सशोभयकार्यतिहारी पुत्र चीते कृपा समरनिष्ठोक्ता च दृष्टा त्वयैव देवी वरदे भुवनत्रयेऽपि त्रैलोक्यम् एतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनीते अपि हत्वा नीता जीवं रिपोगण भयमप्यपास्तो मस्माकं ओनमदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टा सवनेन नः पाहि चापजानिः सवनेन च प्राच्यां रच परातीच्यां च चण्डिके रच दक्षिणे ब्राह्मणेनात्मशूलस्य पुत्रस्यां तथेश्वरे सौम्या
नामानि यानि रूपाणि त्रैलोक्ये विचरन्ति यानि चातर्थ्यघोराणि तेरचस्माङ्गस्तथा भुवं खड्गशूलगदादीनि यानि चास्त्राणि ते अम्बिके करपल्लवसङ्गिनि तेरस्मानरच सर्वतः ऋषिर्वाच एवं अस्तुता सूर्यदिव्ये कोसोमेरनन्दनो ददवे अर्चिता जगतां दात्रे तथा गन्धानुलेपने भक्त्या समसते श्रीदशैर्दिव्यैर्धूपेस्तो धूपिता प्राह प्रसादसुमुखे समस्तान् प्रणतान् सुरान् देव्योवाच व्रियतां त्रिदशा सर्वे यदसमतोऽभिवाञ्छितं देवावचो भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः सद्रोरस्माकं महिषासुरः यदि चापि वरो देयस्व यास्माकं महेश्वरे संस्मृता त्वमनो हिंसेथा परमापदः यशस्य च मतर्यः सतवेस्त्वाम् हस्तोऽस्यत यमलानने तस्य भीतर देवी भवेर्दारादे सम्पदां हृदये असमतप्रसन्ना त्वं भवेथा सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवीर्जगतोऽर्थे तथात्मनः तथेतयुक्त्वा भद्रकाली बभुवानतरहिता नृप इत्येतत् कथितं भूपसम्भुता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयाहितेशिनी पुनश्च गौरीदेहात्सा समुद्भूता यथा भवत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयो रचनाय च लोकानां देवानामुपकारिणी तच्चनुष्व मया आख्यातं यथावत् कथयामि ते इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रार्ते स्तुतिर्नाम चतुर्थोऽध्यायः पंचमोऽध्यायः विनियोगः यस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टोपछन्दः भीमाशक्तिः ब्राह्मी वीर्यं सूर्यतत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम् घण्टासोलहलानि शङ्खमुसले चक्रं धनो सायकं हस्ताभजेर्दधतिं धनान्तविल्ल सचितां सोतुल्यप्रभां गौरी देशमोद्धवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वती मनोभजे शुम्भादि दैत्यार्दिनीं ॐ
क्लीं ऋषिर्वाच पुरा शुम्भ निशुम्भाभ्यां शूराभ्यां सजीवतेः त्रैलोक्यं यज्ञभागश्च ऋता मदबला स्यात् तावेव सूर्यतां तद्वदधिकारं तथेन्दवं कुबेरमथ यां यं च चक्राते वरुणस्य च तावेव पवनारदिं च चक्रतुर्वैनकर्म च ततो देवा विनिर्दूता भ्रष्टराज्याः पराजिताः प्रेताधिकारा स्त्रीदशास्ताभ्यां सर्वे निर्ययाकृताः महासौराभ्यां तां देवीं संस्मरन्त्य पराजितां त्यास्माकं वरो दत्तो यथा आप्तसो अस्मृता किला भवतां नास्यस्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिंवन्तं नगेश्वरं जगमोस तत्र ततो देवीं विष्णुमायां प्रतुष्टो देवावोचो नमो देव्ये महादेव्ये शिवाये सततं नमः नमः प्रकृते भद्राये नियता प्रणताः संताम रौद्राये नमो नित्याये गौर्ये दात्र्ये नमो नमः ज्योत्सनाये चेन्दोरूपिण्ये सुखाये सततं नमः कल्याण्ये प्रणतां वृद्ध्ये सिद्धे कुर्मो नमो नमः नैकृत्ये भोवेतां लक्ष्मये श्रवणाय नमो नमः दुर्गाये दुर्गपाराय साराय सर्वकारिण्ये ख्यात्ये तथे कृष्णाय धूम्राय सततं नमः अति सौम्याति रौद्राय नतास्तस्ये नमो नमः नमो जगत् प्रतिष्ठाय देव्ये कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमायेति संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चिन्नित्याभिधीयते हे नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु नेत्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चोदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणां अधिष्ठात्री भूतानां जाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदिव्ये नमो नमः चेतिरूपेण या कृतसन्नमेतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सूर्ये पूर्वं वेश्यसंश्रिया तथा सूर्येन्द्रे दिनेशो सेविता करोतु सा नः शुभहेतोरेश्वरी शुभानि भद्राण्यविहन्तो चापदः या साम्प्रतं चोदत दैत्याकापिते रश्माभिरीसा च सूर्यैर्नमस्यते या च अस्मृता तत्क्षणमेव अन्तिनः सर्वापदो भक्ति विनम्र मूर्तिभिः ऋषिर्वाच एवम् अस्वादियुक्तानां देवानां तत्र पार्वती सनातुं भयाययो तोये जानव्या नृपनन्दन सा ब्रवीतां सूरान् स्वघोरभवद्
पादैः अस्तूयते यत्र शरीरकोशतस्य चास्याः समुद्धुता ब्रवीचिवा अस्तोत्रं ममेतत् क्रियते शुम्भदैत्यनिराकृतेः देवे समेते समरे निशुम्भेन पराजिते शरीरकोशागतस्याः पार्वत्या निःसृताम्बिका कोशेते समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तो कृष्णा भूतशापे पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततो अम्बिकां परमं रूपं विभ्राणां शोमनोहरं ददर्श चण्डो मुण्डश्च वेद्योः शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काव्यास्ते स्त्रीमहाराजा भास्यन्ति हिमाचलं चेनेव तादृक् कवचिद्रूपं दृष्टं केनचिदुत्तमं व्यागां काव्यसो देवी गृह्यतां चासूरेश्वर स्त्रीरत्न मते चार्वङ्गे गोतयन्ति दिशे स्त्रीत्वसा सातो तिष्ठति दैत्येन्द्र तां भवान् द्रष्टो मरहति यानि रतनानि मणयो गजास्वादिनी वे प्रभो त्रैलोक्ये तो समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजात सरोज्जायां तथैवोच्चैः शर्वाय विमानं हंसयोगमेत तिष्ठति ते अग्ने रत्नभूतमिहानितं यदासि द्वेद सोऽधरुतं निधीरेश महापद्मः समानीतो धनेश्वरा किञ्जलगिरिं ददो चाभिर्मालां मलां पङ्कजां क्षत्रं देवारोणं गेहे काञ्चन स्रावितिष्ठति तथायाम् अस्यन्दनवरो यः पुरा आसीत् प्रजापतेः मृत्यो रोदक्रान्तिदा नाम शक्तिरेष त्वया हृता वाससलिलराजस्य भ्रातोस्त्वपरे निशुम्भ्यास्यापि जातस्य समस्ता रत्नजातयः वैनरपि ददो तुभ्यं गणेशोऽजेज वाससि एवं दैत्येन्द्ररत्नानि समस्तान्यायितानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्यमान गृह्यते ऋषिर्वाच निस्मयेति वचा शुम्भ सदा चण्डमुण्डयो प्रेष्यामास सुग्रीवं दूतं दिव्या महासुरम् इति चेति च वक्त्वया सा गत्वा वचनानमं यथा चाव्येति सम्प्रीत्या तथा कार्यं त्वया लघो स तत्र गत्वा यत्रास्ते सेलोदेशे अतिशोभने सा देवी तां ततः रासल्लचनं मधुरया गिरा दोतवाच देवी तेजेश्वरः शुम्भस्य त्रैलोके परमेश्वरः दोतोऽहं
प्रेषितः केन त्वदसकाश विहागतः अवयाताज्ञा सर्वासो यः सदा देव्यो निसो निर्जिताखिल दैत्यारिः स यदा शृणुष्व तत् मम त्रैलोक्यं खिलं मम देवावसानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोके वररत्नानि मम वस्यानि यशेस्तः तथैव गजरत्नं च हृत्वा देवेन्द्रवानं क्षीरोदमदनोददुदमशवरत्नं ममामरे ओचे शर्वः शसङ्गयं तत प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु सुरेषु च रत्नभूतानि भूतानि तानि मयैव शोभने हे श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वम् अस्मानुपागच्छ यतो रत्नभोजो वयं मां वा ममानुजं वापि निशुम्भमुरो विक्रमं भज त्वं चञ्चलापाङ्गीं रत्नभूतासि वेयतः परमेश्वर्यं तोलं प्राप्स्यसे मत्परिग्रहात् एतद् बुधया समालोच्य मत्परिग्रहतां व्रज ऋषिर्वाच इति युक्ता सा तदा देवी गम्भीरानतः अस्मिता जगो दुर्गा भगवती भद्रा या एदं धार्यते जगत् देवोवाच सत्यमुक्तं त्वया नात्र मिथया किञ्चित् वयोहितं त्रैलोक्याधिपतिः शुम्भो निशुम्भस्य चापि तादृश किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामलबोधे त्वात् प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दर्पं वैभोहति यो मे प्रतिफलो लोके स मे वज्रा भविष्यति तदा गच्छतो शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किञ्चिरेणात्र पाणिन्द्रियान्तुं मे लगो दोतवाच अवलिप्तासि मेवं त्वं देवी ब्रूहि ममाग्रत त्रैलोक्य कः पुमाङ्ग अस्य तिष्ठेदग्रे शुम्भनिशुम्भयो अन्येषामपि दैत्यानां सर्वे देवानावेयुधे तिष्ठन्ते सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राज्ञा सकला देवासतसतुरेषां न संयुगे सोमवादीनां कथं तेषां श्रीप्रियास्यसि सम्मुखं सा त्वं गच मयेवोक्ता पार्श्वं शोमनिशम्भयो केशाकर्षन् निर्धुतगौर्वा मागमिष्यसि देवोवाच एवमेतद् बलिशुम्भो
निशुम्भस्य चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स त्वं गजमयोक्तं ते यदेतत् सर्वमादृत तदा चक्ष्वा सुरेन्द्राय च स च योक्तं करोतु तथा इति श्रीमार्कण्ड्ये पुराणे श्रावणके मन्वन्तरे देवी महात्म्ये देव्या दूतसंवादो नाम 5 अध्यायः।